നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर മാരാർജി. തിരുവനന്തപുരം കണ്ണൂർ जनशताब्दी रेल् यात्रायानस्य आलुव रेल् निस्थाने द्विनिमेषं परीक्षणरूपेण स्थगनं कृत्वा पश्चिम रेल्वे संघः एतदर्थं निर्णयश्च दक्षिण रेल् संघेन कृतः अस्ति. अस्मिन् मासे 22 दिनात् प्रभृति एव जनशताब्दी यानं स्थगयिष्यति. अनन्तपुरी रेल् निस्थानात् कण्णूर रेल् निस्थानयात्रायां रात्रौ 7:19 समये एव आलुवा रेल् निस्थानमागत्य निमिषद्वयात् परं प्रस्थास्यति. प्रभाते कण्णूर अनन्तपुरी यात्रायां 8:48 समये आगत्य निमिषद्वयात् परं प्रस्थास्यति च. इरान् US राष्ट्रयोः मिथः सञ्जाते युद्धपश्चात्तले भारतराष्ट्रवाणिज्यसङ्घानां बृहत् मूल्यच्युतयः अजायन्त. विपणिमूल्ये प्रथमस्थानानि आवहताम् आगोलशतव्यवसायसङ्घानां नामसु भारतवाणिज्यसङ्घाः निष्कासिताः अभवन्. पूर्वं रिलयन्स् इण्डस्ट्रीस्, HDFC बैंक, भारती एयरटेल, TCS सङ्घाः आगोलवाणिज्यशतमूल्यसङ्घे आसन्. 25-द्विसहस्रतमे वर्षे अन्ताराष्ट्रश्रेण्यां 57 स्थानम् आवहन् रिलयन्स् सङ्घः अस्मिन् वर्षे 6 संख्यास्थाने अधः अवर्तत. 97 स्थानम् अलङ्कुर्वन् HDFC वित्तालयश्च 90 स्थाने च अधोगतः अस्ति. धन्यवादः.